शान्ताकारं भुजगशयनं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। सर्वेषां पुनः पुनः स्वागतम्। संस्थान पक्षः यदा यदा बौद्धिक सत्रस्य आयोजनं भवति अस्माकं कृते हर्षस्य विषयः भवति, यतोहि ज्येष्ठानां मार्गदर्शनं सर्वत्र आवश्यकं भवति। यदा यदा एतानि सत्राणि आयोज्यन्ते एतेषु सत्रेषु सर्वप्रथमं वयं वैदिकमङ्गलाचरणेन स्वागतीकुर्मः। अतः अस्य सत्रस्य प्रारम्भः अपि वैदिकमङ्गलाचरणेन भवति। अतः अहं वैदिकमङ्गलाचरणाय श्री श्री गुरुकुल बोधगया विहारतः सामूहिकं छात्रसमूहम् आह्वयामि, आगत्य मङ्गलाचरणं करोति। सर्वेभ्यः नमो नमः। ओम श्री ओम श्री महासरस्वत्यै नमः। ओम श्री गुरुचरणकमलेभ्यो नमः। ओम श्री वेदपुरुषाय नमः। गणनाथ सरस्वते रविशुक्र बृहस्पते संस्मरे नित्यं वेदवाणी प्रवर्तये। नीलोत्पलदलाभासस्सामवेदो हयाननः। अक्षमाला विदो दक्षेपामेकं द्वदरस्मृतः। ॐ नमः सामवेदाय।
नमो नमः महोदय। बहु सुन्दरम्। अस्माकं संस्कृति सनातन संस्कृति। यदा एषः ध्वनिः अस्माकं कर्णविवरं प्रति गच्छति, अस्माकं सर्वेषां मनांसि पवित्राणि भवन्ति। अतः अस्माकं परम्परा विरला एव अस्ति। एतत् एतत् वैदिकमङ्गलाचरणमासीत्। इदानीं वयं लौकिकमङ्गलाचरणरूपेण मातुः सरस्वत्याः आराधनां कुर्मः। मातुः सरस्वत्याः आराधनायै अहं निवेदयामि दीप्ति चौधरी भगिन्यै। दीप्ति भगिनी आगच्छति। आं महोदय। वीडियो उद्घाट्य। सर्वेभ्यो नमो नमः। या कुन्देन्दु तुषारे हारे धवला, या शुभ्रे वस्त्रावृता, या वीणा वरदण्डमण्डितकरा, या श्वेतपद्मासना, या ब्रह्माच्युत शङ्कर प्रभृतिभिः देवैः सदा वन्दिता, सा मा पातु सरस्वती भगवती निःशेषजाड्यापः। शुक्लां ब्रह्मविचारे सारे परमा, आद्यां जगद्व्यापिनी, वीणा पुस्तकधारिणीम् अभयदाम्, ज्ञानधिकारापहाम्, हस्ते स्फाटिका मालिका विदधतीम्, पद्मासने संस्थिता, वन्दे तां परमेश्वरी भगवतीं, बुद्धिप्रदां शारदां। धन्यवाद। बहु सुन्दरम्। मातुः सरस्वत्याः आराधनायाः परं वयं प्रतिदिनम् अस्माकं कक्षायाम् एका संस्थानगीतिका भवति। इदानीं तां संस्थानगीतिकां श्रोतुम् अहं कुमुद भगिन्यै निवेदयामि। कुमुद भगिनी आगच्छति संस्थानगीतिकायै। सर्वेभ्यो नमः।
श्रुतिसार भार विचारहारं ग्राहयत् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनि महापुरुषादिभूषित संस्कृतं जनयत् श्रुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीय रचना सारकङ्गुळिमन्दिरम् भवभूति पञ्चमवेद भारत भावभावनचन्दिरम् कवि कालिदास कलाकलापं दर्शयत् कवि संश्रितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् प्राकृतकवित्वविकासकं मृदुपालिकाव्यविभावकम् पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकम् भाषा प्रसारणधर्मलीनम लौकिकं बुधभावितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् योग प्रयोग पुरोहितादि सुराष्ट्र वैभव रक्षकम् निद्रानिमीलित चक्षुषां द्रुतमेव नेत्र विमोचकम् साहित्य दर्शन मूलभित्ति नवीन कवि गुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्। धन्यवादः महोदय। सर्वेभ्यः नमो नमः। बहु धन्यवादः भगिनी, बहु सुन्दर मधुरः कण्ठः भवत्याः। अग्रे वयम् एकं संस्कृतगीतं शृणुमः। संस्कृते अपि गीतानि भवन्ति, तानि गीतानि श्रोतुं कुत्र गच्छामः? अत्र अस्माकं बौद्धिकसत्रे गीतस्य अपि आयोजनमस्ति। अतः अहं निवेदयामि धनञ्जय शर्मा महोदय आगच्छतु। नमो नमः सर्वेभ्यः। नमो नमः। संस्कृतस्य सेवनं संस्कृताय जीवनं। संस्कृतस्य सेवनं संस्कृताय जीवनं। लोकहित समृद्धये भवतु तनुसमर्पणम्। लोकहित समृद्धये भवतु तनुसमर्पणम्।
संस्कृतस्य सेवनम् कार्यगौरवं स्मरन् विघ्नवारिधिन्तरन् कार्यगौरवं स्मरन् विघ्नवारिधिन्तरन् लक्ष्यसिद्धिमक्षिसात् करोमि सोद्यमः स्वयं लक्ष्यसिद्धिमक्षिसात् करोमि सोद्यमः स्वयं यावदेति संस्कृतं प्रतिजनं गृहं गृहं यावदेति संस्कृतं प्रतिजनं गृहं गृहं तावदविरतागतेस्तावदनुपदं पदं तावदविरतागतेस्तावदनुपदं पदं संस्कृतस्य सेवनं संस्कृताय जीवनं कामयेन सम्पदं भोगसाधनं सुखं कामयेन सम्पदं भोगसाधनं सुखं किञ्चिदन्यदाद्रिये विना न संस्कृतोन्नतिम् किञ्चिदन्यदाद्रिये विना न संस्कृतोन्नतिम् गौरवास्पदं पदं नेतुमद्य संस्कृतम् गौरवास्पदं पदं नेतुमद्य संस्कृतम् बद्धकटिरयं जनो निधाय जीवनं पणम् बद्धकटिरयं जनो निधाय जीवनं पणम् संस्कृतस्य सेवनं संस्कृताय जीवनं भाषिता च वागियं भाषिता भवेत् ध्रुवम् भाषिता च वागियं भाषिता भवेत् ध्रुवम् भाष्यमाणतां समेत्य राजतां पुनः शिरम् भाष्यमाणतां समेत्य राजतां पुनः शिरम् भरतभूमिभूषणं सर्ववाग्विभूषणं संस्कृतिप्रवाहकं संस्कृतं विराजताम् संस्कृतिप्रवाहकं संस्कृतं विराजताम् संस्कृतस्य सेवनं संस्कृताय जीवनं संस्कृतस्य सेवनं बहु सम्यक् धनञ्जय महोदय, धन्यवादः। बहु उत्तमं गायति भवान्। अग्रे अस्माकं समन्वयकेषु अहं राधा महोदयायै निवेदयामि, आगत्य अतिथिपरिचयं स्वागतभाषणं च कारयति। देववाणीं वेदवाणीं मातरं वन्दामहे। अस्मिन् सत्रे समागतेभ्यः सर्वेभ्यः सादरं नमस्कारः। पाठेयेम संस्कृतं जगति सर्वमानवान् प्रापयेम भारतं सपदि परं वैभवम्। जगति संस्कृतं प्रसारयितुं जनभाषा संस्कृतं कर्तुं प्रयत्नरता वर्तते। योगप्रयोग पुरोहितादिषु राष्ट्रवैभव रक्षकं निद्रानिमीलित चक्षुषां द्रुतमेव नेत्रविमोचकं साहित्य दर्शन मूलभित्ति नवीन कविगुण शोधकं संस्थानमेतद् जयतु भुवि उत्तरप्रदेशजमद्भुतम् एतादृशम् उत्तरप्रदेश संस्कृत संस्थानं निरन्तरं निखिले अपि उत्तरप्रदेशे संस्कृतस्य ध्वजं समुन्नेतुं विविधाः योजनाः सञ्चालयति। तासु अन्यतमा काचित् विशिष्टा एका योजना ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजना वर्तते। इयं योजना उत्तरप्रदेशे न अपि तु देशे विदेशे च संस्कृतस्य ध्वजं समुन्नेतुं प्रयत्नशीला वर्तते।
अस्मिन् प्रेरणासत्रे भवतीनां च हृदयं स्वागतम् अभिनन्दनं च विद्नोमि। अत्र जन्म सहस्रैरपि शतं कदाचिल्लभते जन्तुर्मानुष्यं पुण्यसञ्चयात्। अद्य अस्माकम् अत्यन्तसौभाग्यं वर्तते यत् संस्कृतस्य परं विद्वांसः संस्कृतानुरागिणः संस्कृतभारत्याः आन्ध्रप्रदेशप्रान्तस्य प्रान्तप्रचारप्रमुखरूपेण दायित्वं निर्वहन्ति। संस्कृतसम्भाषणे प्रशिक्षणे सङ्गठनकार्ये च दक्षाः 23 वर्षेभ्यः संस्कृतमातुः सेवां कुर्वन्तः वर्तन्ते। इमे महाभागाः संस्कृतकार्याय सर्वदा सर्वविधप्रकारेण योगदानं प्रयच्छन्ति। नात्र कश्चित् संशयः। अस्मिन् कार्यक्रमे अस्मन् मध्ये समागत्य अस्मान् प्रेरयितुं विराजमानाः वर्तन्ते श्रीमन्तः श्रीरामकृष्णवर्याः। महोदयानाम् अस्मिन् कार्यक्रमे वाक्वचोभिः हार्दं स्वागतम् अभिनन्दनं च विद्नोमि। सत्रस्य प्रेरणादायकानाम् अस्मत् संरक्षकाणां मान्यनिदेशकानां विनय श्रीवास्तव महोदयानां प्रभारीरूपेण अस्याः योजनायाः दायित्वं निर्वहन्ति संस्थानस्य प्रधान सहायकाः श्री भगवान सिंह चौहान महोदयानां च हार्दम् अभिनन्दनं विद्नोमि। समग्र प्रशिक्षणं येषां नेतृत्वे सम्पद्यते तादृश प्रशिक्षण प्रमुखानां श्री सुधीष्टकुमार मिश्र महाभागानाम् अपि हार्दं स्वागतम् अभिनन्दनं च विद्नोमि। योजना समन्वयने कक्षा प्रबन्धने प्रशिक्षक प्रबन्धने च निरन्तरं निरतां प्रशिक्षण समन्वयकानां श्री धीरज मैठानी महोदयानां श्री दिव्यरंजन महोदयानां च हार्दं स्वागतम् अभिनन्दनं च विहरामि। अस्मिन् कार्यक्रमे प्रशिक्षण गणस्य मङ्गलाचरणं गीतिका प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं कृतवन्तः तेषां शिक्षार्थीनाम् अन्येषाम् उपस्थितानाम् एवं च लखनऊ संस्कृत संस्थानस्य अन्य कार्यकर्तॄणां च हार्दं स्वागतम् अभिनन्दनं च विनोमि। संस्थान पक्षतः कार्यक्रमे अस्मिन् समागतानां सर्वेषां वाक्पुष्पैः हार्दं स्वागतं क्रियते। नाधिकमुक्त्वा अत्रैव सवाणीं विरमामि। स्वागताय मह्यम् अवसरं कल्पितवते संचालक महोदयाय अपि कोटिशः धन्यवादं विनोमि। नमस्कारः सर्वेभ्यः। बहु धन्यवादः महोदयै। संस्थानस्य इतिवृत्तकथनम् उक्त्वा अस्मान् सर्वान् एतत् ज्ञानं प्रदत्तवती। कथं कुत्र चलति, किं संस्थानं च करोति। अग्रे वयं साक्षात् अनुभवकथनाय पंकज महोदयाय अहं निवेदयामि। पंकज महोदय आगच्छति, अनुभवकथनं वदति। नमः सर्वेषां महोदयाः। अस्मि यदि जनाः कथयन्ति भारत यत्र समाः ददाति सज्जनाः। वयम् अत्र भवति एव किन्तु अत्र उपहासः न प्रशिक्षकः करोति, परं समाधानं ददाति। इदं मम प्रथमम् अनुभवम् अस्ति। द्वितीयः अनुभवः अस्ति एक दोहा अस्ति, एक घड़ी आधो घड़ी, आधो की बुनियाद तुलसी
भवति कीर्तयः भवति चेत् धन्यवादः पंकज महोदय। पंकज महोदय धन्यवादः। उत्तमा ध्वनिः कदाचित् न आगच्छति, भवान् पूर्वमेव उक्तवान् आसीत्, अतः चिन्ता नास्ति, पुनः अवसरः दीयते अग्रिमे वाक्यद्वयं हाँ वदतु वदतु। अत्र न केवलं सम्भाषणं भवति, वर्ण अभ्यासम् अपि अभ्यासः कार्यं भवति। यथा घण्टा यावत् तु प्रश्नः भवति, भवति धन्यवादः महोदय, बहु धन्यवादः भवतः। ध्वनि तो उत्तमा नासीत्, किन्तु वयम् अनुभवकथनं श्रुत्वा इति अपेक्षामहे। संस्थाने इदानीं यत् कार्यं चलति तत् उत्तमं, जनाः तस्मात् लाभं प्राप्नुवन्ति। अग्रे यस्य क्षणस्य यस्य कालस्य प्रतीक्षां वयं सर्वे कुर्मः स्म, सः कालः तत्क्षणम् इदानीम् आगम्यते। अहम् अधिकं विलम्बं न कृत्वा साक्षात् अस्माकम् अतिथि महोदयाय श्रीमते शिवरामकृष्ण महोदयाय निवेदयामि, महोदय आगत्य अस्मान् प्रेरयतु। नमो नमः सर्वेभ्यः। मम ध्वनिः श्रूयते किल महोदय? शशिकान्त महोदय। हाँ श्रूयते महोदय। श्रूयते, अस्तु, धन्यवादः। प्रथमतया उत्तरप्रदेश संस्कृत संस्थानस्य संस्कृत प्रचार प्रसार संदर्भे संस्थानस्य या नीति पद्धतिः परिश्रमशीलता वर्तते तस्यै मम नमांसि। तत्र संयोजकरूपेण, शिक्षकरूपेण, मार्गदर्शकरूपेण बहवः योजिताः किं निमित्तं? संस्कृत विकासाय। अतः सर्वे ये कटिबद्धाः वर्तन्ते तेभ्यः अपि मम नमांसि भूयांसि। एवमेव अत्यन्तं श्रद्धया प्रथमस्तरे केचन छात्राः अत्र सम्मिलिताः इति अहं श्रुतवान्, द्वितीयस्तरस्य छात्राः अपि अत्र सम्मिलिताः इति श्रुतवान्। तेषां श्रद्धायै अपि मम नमांसि। यतः अस्मिन् युगे अस्मिन् काले संस्कृतस्य अध्ययनस्य आवश्यकता अतीव वर्तते। अस्तु, अहम् एतावत् पर्यन्तम् उत्तरप्रदेश संस्कृत संस्थान पक्षतः जगद्व्यापकं कार्यम्, ईश्वरीयं कार्यं यत् जायमानं वर्तते, प्रचार्यमानं वर्तते, बहुभिः मया श्रुतम्, अपि च दृष्टम्। शिक्षकाणां कटिबद्धतां दृष्टवान्। एकवारम् अस्मिन् गणे ये केचन सन्ति, केचन उद्योगिनः सन्ति, केचन बालाः सन्ति, काश्चन गृहिण्यः सन्ति, केचन अधिकारिणः सन्ति, सर्वविधजनाः अत्र सम्मिलिताः सन्ति। संस्कृतकक्षा नाम सर्वेषां, संस्कृतं सर्वेषां, संस्कृतं सर्वत्र। यत् इदमेव उत्तरप्रदेश संस्कृत संस्थानस्य ध्येयम् इति ज्ञायते। संस्कृतं सर्वेषां, केवलं पण्डितानां न, सर्वेषां जगति विद्यमानानां सर्वेषामपि अस्ति संस्कृतं। केवलं विद्यालयेषु न, संस्कृत संस्थासु न, सर्वत्र, गृहे, नगरे, ग्रामे, विश्वे, सर्वत्र संस्कृतं यत् उद्देश्यमस्ति तस्य कार्यान्वयने सफलताम् आप्नोति उत्तरप्रदेश संस्कृत संस्थानम् इत्यत्र
नास्ति लेशमात्रोऽपि संशयः। अतः ये शिक्षार्थिनः वयं स्मः, अहम् इदानीं केवलं मम अभिप्रायं प्रस्तोतुं नागतोऽस्मि। वयं मिलित्वा किञ्चित् चिन्तयामः। संस्कृत पठनेन भवन्तः प्रथमस्तरं समापितवन्तः, द्वितीयस्तरं समापितवन्तः, इदानीं वयं चिन्तयामः अस्माकं कर्तव्यं किम्। अस्तु, उत्तरप्रदेश संस्कृत संस्थानं बहुविध कक्षाः चालयति, अद्भुतमस्ति। परं वयं छात्राः भूत्वा किं कुर्वन्तः स्मः? अहम् इदानीम् एकं प्रश्नं करोमि, सर्वे समाधानं संख्यारूपेण मेसेज बॉक्स मध्ये स्थापयन्तु। उत्तरप्रदेश संस्कृत संस्थानस्य संस्कृत प्रचार कार्य विषये अहं 10 जनेभ्यः उक्तवान्, अथवा कति जनेभ्यः अहम् उक्तवान्, केपि तथा सन्ति। अहं 10 जनेभ्यः उक्तवान्। 10 नंबर स्थापयन्तु मेसेज बॉक्स मध्ये। अहं 10 जनेभ्यः उक्तवान्, 100 जनेभ्यः उक्तवान्। संस्कृत संस्थानस्य अहं तु प्रतिदिनं कक्षाम् आगच्छामि, परम् अहं 10 जनेभ्यः उक्तवान्, 20 जनेभ्यः उक्तवान् उत्तरप्रदेशस्य संस्कृत संस्थानस्य विषये। एतद् एकं के अस्ति वा, स्थापयन्तः सन्ति वा? वस्तुतः मोबाइल मध्ये पश्यन् अस्मि। अस्तु, इदम् एकम् अस्माकं कर्तव्यम्। एतावता अहं रैल्वे स्थानके अस्मि, अतः शब्दः श्रूयते बाह्यतः। अस्तु, कृतज्ञता इति वदामः। वयं निःशुल्कं पठन्तः स्मः। उत्तरप्रदेश संस्कृत संस्थानं निःशुल्करीत्या संस्कृतं पाठयति। जगति को वा एतादृश सेवा कार्यं करोति? तर्हि ऋणं, संस्कृत ऋणं, ऋषि ऋणं, मातृऋणं, पितृऋणम् इति वदामः। तद्वत् संस्कृत ऋणम् उत्तरप्रदेश संस्कृत संस्थानस्य वयं संस्कृत ऋणिनः भवामः। तर्हि तस्य ऋणं कथं निवारयामः, ऋणं कथं पूरयामः? उपायान् वदन्ति वा? उपायान् वदन्तु कृपया। किं किं कार्यं कुर्मः चेत् संस्कृत ऋणं पूरितं भवति? संस्थानस्य अस्माकं संस्कृत ऋणमस्ति। उपायान् वदन्तु कृपया। अन्यान् पाठयित्वा एकं कार्यं। द्वितीयं, लघु लघु उपायाः, लघु लघु कार्याणि एव कुर्मः चेदपि बहु कार्यं सिद्ध्यति। उदाहरणार्थं गृहं गृहं गच्छामः। एतत् निःशुल्कशिक्षा अस्ति। अपि च गृहतः पठामः, कुत्रापि कोचिंग सेंटर गन्तव्यस्य आवश्यकता नास्ति। एवं चिन्तनं करणीयम् अस्माभिः। गृहं गृहं गच्छामः। मम वीथ्यां 20 गृहाणि सन्ति। मम कर्तव्यमस्ति, अहं गृहं गृहं गच्छामि, पञ्जीकरणं कारयामि। शक्यते वा? शक्यते चेत् थम्स अप स्थापयन्तु। कार्यं कष्टमस्ति वा? वयं बहूनि गृहाणि गच्छामः, तत्र गत्वा बहूनि विषयान् वदामः। तेषां स्थाने उत्तरप्रदेशस्य संस्कृत संस्थानस्य सेवा विषये, विविध संस्कृत कार्यक्रमाणां विषये अहम् अद्य आरभ्य वदामि इति एकः सङ्कल्पः। इतोपि अत्र संस्कृताय एकं गीतं गीतवान् अपि, संस्कृतस्य सर्वं समर्पणमिति। एकं तु अध्ययनं। संस्कृतस्य विषये बहवः बहु वदन्ति भो। संस्कृतस्य विषये को वा न जानाति? सत्यं वा न वा? सर्वे जानन्ति संस्कृतस्य विषये। संस्कृतं देवभाषा, संस्कृते रामायणमस्ति, भगवद्गीता अस्ति, भारतमस्ति, सर्वमस्ति। किं नास्ति? सर्वमस्ति। परं किमस्ति? पठति चेदेव ज्ञायते। तर्हि पठनार्थं वयं संस्कृतकक्षासु किं प्रथमसोपानं? संस्कृतसम्भाषणम्। गृहे
अहं संस्कृतेन वदामि तादृश हस्तम् उपरि कुर्वन्तु। मम गृहे अहं मात्रा सह पित्रा सह कति जनाः सन्ति? इदं कार्यं संस्कृतो उत्तमम् उत्तमं। ये गृहे अपि संस्कृतं वदन्ति नियतरूपेण तेभ्यः अभिनन्दनानि। तदेव प्रथमं कर्तव्यं। संस्कृतकक्षा इत्युक्ते केवलं सायङ्काले 7 to 8 वा 8 to 9 वा न। 7 to 8 किमस्ति? सायङ्कालकक्षा किमस्ति? वस्तुतः तदेव प्रेरणाकक्षा। अद्य अहं यद् वदामि तद् प्रेरणाकक्षा नास्ति। वस्तुतः प्रतिदिनं भवतां शिक्षकाः अत्यन्तं सहनेन भवतः सर्वान् पाठयन्ति, नाम्ना आह्वयन्ति। नीति भगिनी, वीरेन्द्र महोदय एकं वाक्यं वदतु, मनोज महोदय एकं वाक्यं वदतु। कदापि अस्माकं विद्यालये, कलाशालासु, विश्वविद्यालयेषु कदापि अस्माकं शिक्षकाः अस्मान् स्वनाम्ना न आह्वयन्ति, अस्माकं सन्देहनिवारणं न पृच्छन्ति, न कुर्वन्ति। परम् अस्माकं संस्थानस्य समर्पितशिक्षकाः, एते सामान्यशिक्षकाः न, समर्पितशिक्षकाः मातृवत् शिक्षयन्ति, संस्कारान् बोधयन्ति। यदि भवन्तः चिन्तयन्ति चेत्, यदि 20 कक्षाः मासे 25 कक्षाः सन्ति चेत् 25 प्रेरणाकक्षाः सन्ति, नास्ति संशयः। तथा भवतां शिक्षकाः पाठयन्तः सन्ति। अहं कक्षाः दृष्टवान् इत्यतः एव अहं सविश्वासं वदन्नस्मि, भवतां शिक्षकाः भवतां प्रेरणादायकाः। भवतां या संस्था निःशुल्करूपेण संस्कृतमाता भवतां मातृरूपेण भूत्वा संस्थानं यदस्ति तद् सर्वदा वन्दनीयमस्ति। तत् संस्थानं तस्य संस्कृतऋणम् आगामिनि काले अचिरादेव अस्माकं दीपावली पर्वदिनं भविष्यति। तस्य उत्सवं वयम् आचरिष्यामः। वयम् उत्तमोत्तमनिर्णयान् कीदृशसन्दर्भेषु स्वीकुर्मः? कीदृशसन्दर्भेषु स्वीकुर्मः? सामान्यतया वदन्तु। विशेषसन्दर्भाः अपेक्षिताः भवन्ति। जन्मदिनोत्सवः, महापुरुषाणां जन्मदिनोत्सवाः, देशसम्बद्ध जन्मदिनोत्सवाः, पर्वसन्दर्भाः। दीपावलिः अस्ति। दीपावलिः अस्माकं संस्कृतज्ञस्य दृष्ट्या कथं भवेत्? संस्कृतदीपः अस्माकं हृदये ज्वलितः भवेत्, प्रकाशितः भवेत्। केवलं वयं देवालये गृहेषु यान् दीपान् वयं ज्वालयामः अथवा ज्वालयिष्यामः केवलं भौतिक प्रकाशनिमित्तं न, आत्मप्रकाशनार्थं। तदर्थं साधनमस्ति, तैलमस्ति संस्कृतं। तस्य तैलेन, संस्कृततैलेन अस्माकं हृदये संस्कृतदीपं प्रकाशयामः, दीपं ज्वालयामः। एकं दीपं स्वीकृत्य अन्यदीपेन सह वयं अन्यदीपमपि ज्वालयामः। तथा अहं संस्कृतं पठन् अस्मि। मम जीवने एतादृशं भाग्यं कदापि ऊहितवान् वा? न। परं प्राप्तं भगवता दत्तं उत्तरप्रदेश संस्कृत संस्थान माध्यमेन मम कृते इदं भाग्यं प्राप्तं। मम शिक्षकरूपेण देवः मानुषरूपेण, दैवं मानुषरूपेण इति वदामः। अस्माकं शिक्षकाः दैवतुल्याः, यतः दैवभाषां पाठयन्तः सन्ति। अस्माकं मुखे सर्वदा म्लेच्छभाषाः भवन्ति। तासां स्थाने मम मुखं संस्कृतं कर्तुम्, अमृतं कर्तुं, मम बुद्धि पवित्रीं कर्तुं भाग्यं प्राप्तम्। इदं भाग्यं पश्यन्तु मित्राणि, यदि वयं गृहे अथवा देवालयं गच्छामः, देवालये अर्चकः पूजां कृत्वा प्रसादम् एकस्मै ददाति वा? सर्वेभ्यः यावन्तः सन्ति तेभ्यः सर्वेभ्यः यच्छति वा? किं करोति अर्चकः? अर्चकः किं करोति? एकः खादति वा? एकः भुक्त्वा मम उदरं पूर्णं सर्वेभ्यः ददाति। इदमेव अस्माकं भारतीय सनातन धर्मस्य लक्षणमस्ति। यत् ज्ञानं प्राप्तं स्वाध्याय प्रवचनाभ्यां मा प्रमदितव्यम्। अस्माभिः यद् ज्ञानं प्राप्तं, यद् अधीतं तद् अन्येभ्यः देयम्। इदं विशिष्टं कार्यं नास्ति। अस्माकं भारतीयानां सनातन धर्मस्य सहज स्वभावः। तत्तु अमृतभाषा अस्ति। दैवदत्त अमृतभाषा, संस्कृतभाषा, मानवीयभाषा अन्येभ्यः अपि ददामि। तेन ममापि देशकार्यं भवति, ममापि समाजकार्यं भवति। इदम् ईश्वरीयं कार्यमस्ति।
एतदेव संस्कृत ऋणम् अनेन मार्गेण मम जीवनपर्यन्तम् अस्तु अहं यत्किमपि विद्यायाः अध्ययनं करिष्यामि परं संस्कृतस्य विषये चिन्तनं यदा करोमि सम्पूर्ण जगत् संस्कृतमयं भवेत् तत्र अहं कारणीभूतः भवेयम् एतदर्थमेव मम जन्म अस्ति क्षीणे पुण्ये मध्यलोके विशन्ति भगवद्गीतायां भवन्तः जानन्ति श्लोकम् वयं सर्वे अमृतस्य पुत्राः परं क्षीणे पुण्ये पुण्यं क्षीणं जातं देव वस्तुतः वयं देवतुल्याः परं केनचित् दोषकारणेन पुण्यं क्षीणं जातम् अतः मानवलोके मर्त्यलोके भूलोके मनुष्यरूपेण जन्म प्राप्य जन्तूनां नरजन्म दुर्लभम् इति वदामः मानव जन्म प्राप्य क्षीणं सम्पादयामः क्षीणं पुण्यं वयं पूरयामः क्षीणं पुण्यं वर्धयामः पुण्यं सम्पादयामः पुण्यं केन कार्येण भवति ईश्वर कार्येण भवति मम कारणेन 100 जनाः आगामिनि चक्रे उत्तर प्रदेश संस्कृत संस्थानस्य प्रथम सोपाने प्रथम स्तरे ते पञ्जीकरणं कुर्युः नूतनाः पञ्जीकरणं कुर्युः एव द्वितीय स्तरं प्रथम स्तरं समापितवन्तः केवलं द्वितीय स्तर समापनेन अहं स्थगितः न भवामि संस्कृते विद्यमानं ज्ञानं सर्वम् अहं सम्पादयामि सम्पाद्य किं करोमि केवलं गृहे उपविशामि किं सर्वेभ्यः मम संगच्छद्धं संवदध्वं वदामः सर्वेभ्यः इदं संस्कृतं प्रसारयामः एतादृश संकल्पः अस्माकम् आगामिनि दीपावली शुभपर्वदिन सन्दर्भे अस्माभिः एतादृश संकल्पः एतादृशम् उत्कृष्टं चिन्तनम् उत्तमोत्तम चिन्तनं कर्तुं शक्यम् इति अहं भावयामि यतः यदि समाजं पश्यामः मित्राणि सर्वे पश्यन्तु तेषां जीवनं जन्म कथं जायते कथं तेषां जीवनमपि समाप्तं भवति मध्ये किमपि विशिष्टं गुणं विशिष्टं कार्यं किमपि कृतं वा भवतां परिसरजनेषु परिचितजनेषु एकवारम् आलोकयन्तु अहं सर्वानपि निवेदयामि ये मातापितरः सन्ति ज्येष्ठाः सन्ति बालान् बोधयामः कुटुम्ब प्रबोधन इति वदामः कुटुम्ब प्रबोधन नाम किम् कुटुम्बे ये नियमाः नीति नियमाः मूल्यानि जीवन मूल्यानि वक्तव्यानि तानि अस्माभिः वक्तव्यानि तर्हि सर्वे मानवाः जन्म प्राप्नुवन्ति पुनः समापयन्ति तेषां मध्ये किं कार्यमस्ति किं विशिष्टं कार्यं ये कुर्वन्ति ते एव विशिष्टाः ते एव आदरं प्राप्नुवन्ति ते एव आद्रियन्ते ये महापुरुषाः सन्ति तेपि अस्मादृश मानवाः एव तेषामपि हस्तोपादौ च सन्ति अस्माकमपि सन्ति यथा ते जीवन्ति तथैव वयं जीवामः परं ते असामान्यं कार्यम् अद्भुतं कार्यं विशिष्टं कार्यं ते चिन्तयन्ति अतः ते विशिष्टाः जाताः तादृश संकल्पाः अस्माकं जीवने अपि अस्माभिः स्वयं स्वीकरणीयाः तदानीमेव अस्माकं जीवनस्यापि सार्थकता भवति अतः लघु लघु कार्याणि आरम्भे क्रमशः तेषां वर्धनम् संस्कृत मित्राणि अहम् अन्यम् एकं प्रश्नं पृच्छामि भवतः कति मित्राणि संस्कृत मित्राणि सन्ति बहवः भवतः प्रत्येकस्य कृते बहवः मित्राणि भवन्ति किल तेषु कति जनाः संस्कृतज्ञाः सन्ति संख्यां स्थापयन्तु कृपया अहं 100 जनान् जानामि तेषु कति जनाः यदि न सन्ति तर्हि प्रथमं मम परिचितान् जनान् अहं संस्कृतं पाठयामि अन्यथा संस्कृतं पठितुं प्रेरयामः प्रथमं प्रेरयामः सुविधा वर्तते सौविध्यं वर्तते गृहतः संस्कृतम् अध्येतुं पठितुं भाषितुं च अवसरः अपि प्रदीयते प्रतिमासं प्रतिदिनं नियतरूपेण कक्षाः चलन्ति वयं प्रेरयामः सम्प्रेरयामः सम्बोधयामः इदम् एकम् अस्माकं निजकार्यं भवेत् इति अहं भावयामि अन्यविषयः संस्कृतेन संस्कृतार्थम् अहं किं करोमि इति प्रश्नः सर्वदा ज्वलितः भवेत् संस्कृतेन किं मिलति किं लभ्यते इति तु वयं जानीमः संस्कृतेन किं लभ्यते मित्राणि भवन्तः वदन्तु
संस्कृतेन किं लभ्यते? अन्म्यूट् कुर्वन्तु, हिन्दी भाषायामपि वक्तुं शक्यते, चिन्ता नास्ति। संस्कृतेन किं लभ्यते मम कृते अथवा समाजाय? संस्काराः। हा, इतोपि आत्मविश्वासः प्राप्यते, आगच्छति स्वयमेव। आत्मविश्वास, स्वयमेव आत्मविश्वासः। अस्तु, ज्ञानम्, अस्तु, सम्यक्। इतोपि संस्कृत से संस्कृति, संस्कृति से महोदय, संस्कार, संस्कार से उत्तमं स्वास्थ्यं स्वयमेव आगच्छति। उत्तमं स्वास्थ्यं प्राप्नुमः। सम्यक्। संस्कृतिः अपि सनातनी ज्ञायते। परं सम्यक्। इतोपि सनातनी परंपरया भवति। सर्वेषां एवं। प्रति दया करुणा इत्यादि भावनां स्वयमेव आगच्छति। वयं जानीमः यत् मम पिता एवं। अस्ति, मम माता अस्ति, मम भ्रातृपरिवारः अस्ति। अहमेव संस्कृतं पठित्वा एव वयं जानीमः। सम्यक्। अन्यत् संस्कृतेन किं ज्ञायते? संस्कृतेन सनातनत्वं, भारतीयत्वं, ममत्वं, कुटुम्बतत्वं सर्वविधं वयं प्राप्नुं शक्नुमः। यत् भवन्तः उक्तवन्तः तत् सर्वमपि संस्कृतेन अस्मभ्यम् उपलभ्यते। तर्हि तादृशाय संस्कृताय अहं किं करोमि? एषः प्रश्नः भवति सर्वदा। तादृशाय दिव्याय, भव्याय, अमृततुल्याय, अमृतत्वाय संस्कृताय अहं किं करोमि? अथवा तादृशम् अद्भुतं, दिव्यं, भव्यम्, अमृतत्वं संस्कृतम् अधीत्य, पठित्वा, ज्ञात्वा अहं किं कुर्वन्नस्मि? इति प्रश्नः स्वस्य प्रत्येकस्यापि भवेत्। वयम् उक्तवन्तः, बहून् अंशान् उक्तवन्तः, बहु लाभान्विता भाषा इति वयम् उक्तवन्तः। परम् अहं किं कुर्वन्नस्मि? मम अध्ययनं केवलं प्रतिदिनं 7 to 8 एव। कक्षा समाप्ता, तर्हि संस्कृतपुस्तकं न पश्यामि, न पठामि। 10 वर्षानन्तरम् अहं वदामि, मम जन्मनि उत्तरप्रदेश संस्कृत संस्थानद्वारा अहं लेवल 2 समापितवान्। लेवल 2 समापितवान्, स्तरद्वयं समापितवान्। एतत् क्वालिफिकेशन् नास्ति। उत्तरप्रदेशस्य संस्कृत संस्थानस्य लक्ष्यं वयं यदि अवगच्छामः, अहम् आरम्भे उक्तवान्, संस्कृतं सर्वेषां, संस्कृतं सर्वत्र। एतदेव मम कार्यम्। अनया दृष्ट्या अहं किं कुर्वन् अस्मि? तदर्थं संस्कृत ग्रन्थाः अध्येतव्याः, संस्कृत पुस्तकानि पठनीयानि, पाठनीयानि, पठितुं प्रेरणीयम्, अवसराः कल्पनीयाः। एतत् सर्वं के कुर्वन्ति? वयं सर्वे, वयं संस्कृत छात्राः, वयं एतादृशं दिव्यं कार्यं प्राप्तवन्तः। एतद् अस्माकं कार्यं। कस्यापि समाजस्य अन्यस्य, वयं समाजे स्मः, एतद् अन्यकार्यं, तेषां कार्यं, मम कार्यं न। मम कार्यं, मम केवलं पठनमेव। अहम् अन्यस्मै कस्मैपि न वदामि इति दोषः। मित्राणि, समाजस्य हानिकारकाः के इति जानन्ति वा? ये अधर्मावलम्बिनः न, ये अधर्मावलम्बिनः सन्ति न, ये सज्जनाः निष्क्रियाः सन्ति, ते एव हानिकारकाः। ये सज्जनाः निष्क्रियाः सन्ति, अत्र सज्जनाः इत्युक्ते किं? संस्कृतज्ञाः। वयं संस्कृतक्षेत्रे स्मः। संस्कृतक्षेत्रं, संस्कृतभाषा समाज समस्यानां निवारणं कर्तुं समर्था वर्तते इति वयं सर्वे जानीमः। ज्ञात्वा किं, कः लाभः? यदि अन्यान् न वदामः, अन्यान् न सूचयामः, गृहे संस्कृतेन न वदामः, तर्हि कः लाभः?
अतः मित्राणि, अन्यदेकं कार्यमस्ति अस्माकं सर्वेषां। समाजं पश्यन्तु, सर्वत्र अधर्मावलम्बिनः अत्यन्तम् उत्साहिनः वर्तन्ते। धर्मावलम्बिनः सर्वे वयं पूजाः कृत्वा निष्क्रियाः भूत्वा मौनेन सर्वं पश्यन्तः स्मः। अस्माकं सविधे विद्यमानं भगवता दत्तं संस्कृतमपि वयं तस्य उपयोगं न कुर्वन्तः स्मः चेत् किं प्रयोजनं? केवलं पठित्वा किं प्रयोजनम्? अतः आगामिनि काले एतत् जनगणना अपि एकं कार्यं भवति। जनगणना जानन्ति, सेन्सस् इति। अस्माकं मातृभाषा का, प्रान्तीय भाषा का इति जनगणना भवति सर्वकारपक्षतः। तदा शक्यते चेत् एकं तु प्रथमं मातृभाषा हिंदी, मलयाळी किमपि अस्माकं भारतीय भाषा। द्वितीय भाषा भवति अवश्यं संस्कृतमिति लेखयामः। शक्यते वा? ये बालाः सन्ति गृहे मातृपितॄन् बोधयन्तु। अम्बा, यदि जनगणना निमित्तं सर्वकारः आगच्छति चेत् संस्कृतम् आवश्यकं चेत् मम मातृभाषा संस्कृतमिति लेखयन्तु, चिन्ता नास्ति। न्यूनातिन्यूनं मम द्वितीय भाषा संस्कृतम्। अहं लेखितवान्। मम मातृभाषा तेलुगु, परम् अहं मम मातृभाषा संस्कृतमिति लेखितवान्, चिन्ता नास्ति। यदि संस्कृतं जीवितं भवति, अस्माकं भारतीय भाषाः सर्वाः अपि उज्जीविताः भवन्ति। यदि अस्माकं संस्कृतमेव नास्ति, एषा भाषाणां मातृभाषा वर्तते, माता वर्तते अस्माकं संस्कृतं, यदि तद् उज्जीवितं समाजे व्यवहारे नास्ति चेत् प्रान्तीय भाषा, अस्माकं मातृभाषा कथं जीविताः भवन्ति? वयम् इदानीमेव अस्माकं मातृभाषायां शुद्धमपि वक्तुं न शक्नुमः। अतः प्रान्तीय भाषाणां संरक्षणार्थं संस्कृतस्य रक्षणम् आवश्यकम्। तत्र जनगणनायां मम दायित्वमस्ति। मम कुटुम्बजनाः सर्वेपि मातृभाषारूपेण वा अथवा द्वितीय भाषारूपेण वा संस्कृतस्य नाम लेखयामः। शक्यते वा? इदमपि एकं समाजकार्यमेव, देशकार्यमेव, सत्यं न वा? अतः मम जीवनकार्यं, मम कार्यं संस्कृतं, मम कार्यं। केवलं पठनार्थं देवः अस्मान् न नियोजितवान्, अत्र किमपि ईश्वरीयं कार्यं कर्तुं योजितवान् इति वयं सर्वे अवगच्छामः। आगामिनि दीपावली यः देवः संकल्पान्, ईश्वरीय संकल्पान् पूरयितुम् अस्मान् साधनारूपेण विनियोगं करोतु, उपयुज्यतामिति अहं सम्प्रार्थ्य भवद्भ्यः सर्वेभ्यः अपि पुनरेकवारं नमांसि सम्प्रकट्य मम सोदरतुल्यः धनञ्जय मिश्र महोदयः मां सूचितवान् अद्यतन कार्यक्रमविषये। तस्मै अपि धन्यवादान् समर्प्य उत्तरप्रदेशस्य संस्कृतसंस्थानस्य कार्यं यशस्वी अस्ति एव, नास्ति संशयः। यत् लक्ष्यं, यानि लक्ष्यानि उद्देशानि सन्ति, ईश्वरः तानि पूरयितुं तादृश उत्तमान् जनान् एव योजितवान्। ये कार्यसाधकाः सन्ति ते एव अस्मिन् संघटने कटिबद्धाः दृश्यन्ते। आगामिनि काले अपि तादृशाः एव संकल्पपूरकाः कार्यकर्तारः समर्पिताः अत्र भूत्वा समाजं संस्कृतमयं, संस्कारमयं कर्तुं या भाषा साधनभूता वर्तते, सा भाषा सर्वत्र यथा प्रसारिता भवेत्, तथा वयं सर्वे सम्भूय मिलित्वा कार्यं कुर्मः। तदर्थं सर्वे कटिबद्धाः इति मत्वा सर्वेभ्यः अहं विरामं स्वीकरोमि। वदतु संस्कृतं, जयतु भारतं। सर्वेभ्यः संस्कृत दीपावली पर्वणः शुभाशयाः। संस्कृत दीपावली पर्वणः, दीपावली सर्वे आचरन्ति, वयं संस्कृत दीपावली पर्व आचरामः, विशिष्टरूपेण आचरामः। संस्कृत विषये गृहं गृहं संस्कृत दीपं ज्वालयामः। एतदेव अस्माकं कार्यम् इति
अहं भावयित्वा विरमामि। धन्यवादः। महोदयस्य अपारः धन्यवादः। महोदयस्य प्रेरणावचानि श्रोतुं वयम् आगतवन्तः। निश्चयेन महोदयस्य वचोभिः वयं प्रेरितवन्तः, प्रेरणां प्राप्तवन्तः च। एतानि वचनानि अस्माकं जीवने आनयानि सन्ति। यतोहि ज्येष्ठाः यदपि वदन्ति तस्य एकमेकं वचनं जीवने पालनीयम्। अग्रे सर्वेषां धन्यज्ञापनाय अहम् अमित शामवेदी महोदयाय निवेदयामि। महोदय आगच्छति, धन्यवादज्ञापनं करोति। बहुशः धन्यवादाः महोदय। सर्वेभ्यः नमस्कारः। उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर भाषा शिक्षण कक्षाणां माध्यमेन प्रेरणा सत्रं समाचर्यते। तस्य अंतर्गते आयोजिते कार्यक्रमेऽस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनम् अस्ति। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य कश्चित् समुपासकः अस्मन्मध्ये समागताः। तावद् अहं संस्कृतविदुषः संस्कृतभारत्याः 23 वर्षेभ्यः कार्यकर्ता। अधुना संस्कृतभारती आन्ध्रप्रदेशप्रान्तस्य प्रान्तप्रचारप्रमुखत्वेन एवञ्च संस्कृतसेवकः संस्कृतसेवाव्रतिनः अस्माकं मार्गदर्शनं कृतवन्तः। तस्मै संस्कृतसमुपासिकाय श्रीमन्तं शिवरामकृष्णमहोदयाय हार्दं धन्यवादं विज्ञापयामि। तथैव सत्रस्य प्रेरणादायकाय अस्मत् संरक्षकाय मान्य निदेशक महोदयाय श्री विनय श्रीवास्तव महोदयाय हार्दं धन्यवादं विज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः यः पर्यवेक्षणं करोति तस्मै योजना सर्वेक्षकाय श्री भगवान सिंह चौहान महोदयाय हार्दं धन्यवादं विज्ञापयामि। तथा च समग्र प्रशिक्षणं येषां नेतृत्वे भवति संपद्यते तादृश प्रशिक्षण प्रमुखाय सुधीष्ट कुमार मिश्र महाभागाय हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने, कक्षा प्रबंधने, प्रशिक्षक प्रबंधने च निरन्तरं निरतेभ्यः येषां मार्गदर्शनं वयं प्राप्स्यामः प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैथाणी महोदयः, श्री दिव्यरंजन महोदयः, सुश्री राधा महोदयायै एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। पुनश्च सत्र संचालकेभ्यः श्री शशिकांत महोदयः, पुनश्च अत्र सत्र संचालकः अपि श्री शशिकांत महोदयः अस्ति। एवञ्च अस्माकं प्रशिक्षण गणे धनंजय महोदयः अस्ति। श्री गणेश द्विवेदी महोदयस्य अपि आत्मीय प्रशिक्षक बान्धवेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। पुनश्च कार्यक्रमे मंगलाचरणं, संस्थान गीतिकाम् अथवा ये स्वप्रतिभा प्रदर्शनं कृतवन्तः एवञ्च अत्र भागं गृहीतवन्तः तेभ्यः शिक्षार्थिभ्यः अत्र उपस्थितानां योजनायाः अस्याः प्राणभूतानां शिक्षार्थिभ्यः तथा च अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः तथा च सामाजिक संस्कृतानुरागिभ्यः हार्दं धन्यवादं विज्ञापयामि। अस्तु, इदानीं कार्यक्रमः अस्माकं समाप्तिं प्रति गच्छति। पुनः एकवारं सर्वेभ्यः पौनः पुण्येन पुनरेकवारं धन्यवादं विज्ञापयामि। सादरं नमस्कारः, नमो नमः। महोदयाय धन्यवादः। कार्यक्रमः बहु उत्तमतया इदानीं गच्छन् अस्ति, किन्तु अन्तिमानि चरणानि यानि भवन्ति तेषु वयं स्मः। इदानीम् अन्तिमे वयं शान्तिमन्त्रं कर्तुं गणेश दत्त द्विवेदी महाभागम् आह्वयामि। आगत्य शान्तिमन्त्रं करोति। धन्यवादाः
वस्तुतः श्रीमन्तः श्रीरामकृष्णमहोदयानाम् उद्बोधनं श्रुत्वा वयं सर्वे अपि प्रफुल्लिताः अभिप्रेरिताः। अद्य वयं सर्वेपि एकं सङ्कल्पं कुर्मः। यथा महोदयः उक्तवन्तः कथं वयं संस्कृतस्य प्रचारं प्रसारं कर्तुं शक्नुमः, तो गृहं गृहं गच्छामः, तत्र निवेदयामः, आगच्छन्तु, अत्र पठन्तु। तत्र निःशुल्क शिक्षा ददाति उत्तरप्रदेश संस्थानम्, अतः आगच्छन्तु। महोदयानां कोटिशः धन्यवादाः। वयं समापयामः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जला गति सारा, छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा। छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। अमरवाड़ी विजयताम्। एका सूचनापि अस्ति यत् लिङ्गमाध्यमेन भवन्तः प्रतिदिनं कक्षाम् आगच्छन्ति, तेन